ओम नर्मदा नमः सिंधवे नमः गंगायै नमः श्री वरुणमूर्तये नमः वारुण्यम्बिका समेत श्री वरुणदेवताभ्यो नमो नमः नानाविध परिमल आग्रेय सर्वदेवानां धूपोऽयं विशेषितः धूपमाध्यापयामि दीपं दर्शयामि आगमनीयं समर्पयामि भोर्भवस्वः प्राणाय स्वाहा प्राणाय स्वाहा ज्ञानाय स्वाहा प्राणाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा आवाजमन्त्रमङ्गलदेवताभ्यो नमः काश्मीरफलं नेत्रमृतं महानैवेद्यं वेदयामि चुम्बकाय विद्महे तन्नो वरुणः प्रचोदयात् श्री वरुणमूर्तये नमो नमः आज्ञनीराञ्जनदीपं दर्शयामि रक्षान्धारयामि योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रभावान् पुष्पवान् प्रजावान् पशुमान् भवति वारुण्यम्बिकामे श्री वरुणमूर्तये नमो नमः वेदोक्तं द्रवपुष्पाञ्जलिं समर्पयामि समस्तोपचारान् समर्पयामि अस्मिन् पुण्याहवाचनजपकर्मणि सर्वेभ्यः ऋत्विभ्यो नमो नमः ब्राह्मणेभ्यो नमः शिवाचार्येभ्यो नमः नम्बूदिरिवर्येभ्यो नमो नमः यथाशक्ति पुण्याहवाचन जप कर्म गुरुद्धाग्राविन्नोगारण्यज्ञारस्य रभिनोऽङ्गारत्नायोगं सिदार्हते अभोष्टामयोगवत्तानभोर्जयसाधना महेरणाय यज्ञसे योगस्यवतमोनदत्तस्य भाजे देहनः वसुदेव मातरः तस्मारङ्गमामो यच्चक्षया यन्वता पापो जनयथाजनः हिरण्यवर्णा सुये पावका यासु जातकस्य भोजा सुन्द्रः अग्निया गच्छन्ति विरूपास्तान आपत्यज्ञज्वाना भवन्तो यासा कुम्राया वरुणो याजमध्ये सत्यानृते भवद्यञ्जनाना मधुसुजसुजयो या पावकास्तान आपत्यज्ञज्वाना भवन्तो यासां देवादिविगृह्णन्ति भग्नय्यान्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोन्दन्ति शुक्रास्तानापत्यज्ञज्योना भवन्तो यासां देवादिविगृह्णन्ति भग्नय्यान्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोन्दन्ति शुक्रास्तानापत्यज्ञज्योना भवन्तो शिवे नमः चक्षुषा विद्युता विश्वयादनुभवत्प्रदेत्वजं मे सर्वाग्मग्नेयं प्रत्यृतो हवे मोमयिवर्जोबलमो जोनिषत्ता पवमानस्वज्जनः पवित्रेण विजर्षिणिः यप्पोदासूनात्मा पुनन्तु मादेव जनाः पुनन्तु वनपोधिया पुनन्तु विश्वायवः जातवेद पवित्रपदे पवित्रेण पुनाहिमा शुक्रेण देवतीज्यते अग्ने कृत्वा कृतो कुम्रण यद्दे पवित्रमक्षिषि अग्ने विद्युतमन्धर ब्रह्मदेन पुनीमहे उभाभ्यां देवतविदः पवित्रेण सर्वेण च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनदी देव्यागादे यद्देवग्वे तनवावीतवृक्षाः तया वदन्तसदमाद्येष वयज्ञस्यामृतयोरयीनां वैश्वानरो रश्मिभिर्मापुनाद पादप्राणेन शिरोमयो भूः द्यावा पृथिवी वयसा पयोभिः हृदावलीगीये मापुनीतान् प्रियद्भिर्विदद्रुभिः परिषिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा पुनुता येनापो दिव्यङ्गिषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यत्पावमानी रत्नेदे ऋभिस्सम्भृतकिम्रसंमहे सर्वकिन्दबोधमज्ञाते त्वयिदं मातरिज्वना कामानीर्योऽज्ञेति ऋभिस्सम्भृतकिम्रसंमहे तस्मै सरस्वती दुःखे क्षीरकिन्दत्कर्मसूदकम् पामानी स्वस्तयनीः सुखाय पयस्वतीः ऋभिस्सम्भृतोऽर्सः ब्राह्मणे कृमलकिं हितम् येन देवा पवित्रेण आत्मानं पुनदे सदा तेन सहस्रधारेण पापमान्यः पुनन्दुमा राजावत्यं पवित्रं ततोऽद्यामगं हिरण्मयं तेन ब्रह्मविदो भजम् भूतं ब्रह्म पुनीमहे इन्द्रग्नेदे सह मापुनाद सोमत्वद्यावरुणस्वबीज्या नमो राजा प्रवणाभिपुनादुमा जातवेदामोर्जिगन्द्यापुनाद भोर्भवस्वः तच्छय्योरावृणीमहे गादुयज्ञाय दैवीः स्वस्तिरत्पुनः स्वस्तिर्मानुषेभ्यः ओर्धञ्जिकादुभेडजम् शन्नो अद्युपदेः सञ्जदुष्पदे ॐ शान्तिः शान्तिः शान्तिः